निवेदयामि तर्पणापङ्गति परमेश्वरं महादेवं महात्मानं महादेवं महापापं हरं देवं हराय नमो नमः। ॐ नमः शिवरुद्राय ते नमः। कालमृत्युहरणं सर्वव्याधि निवारणं देवपादुकं शिरसधारणं पुनर्जन्म न विद्यते महादेवं सर्वलोकानुग्रहकारकं शिवम् एकं परं ब्रह्म शिखराय नमो नमः। ॐ नमः शिवारुद्राय ते नमः। ಅವನು ಧೂಪಡಿ写起来的，还我。 మహాదేవం సర్వలోకం శివం ఏకం। নয়া নাই। మహాదేవం సర్వలోకం ବାଟରେ ନାହିଁ दीपं तुभ्यं समर्पयामि। दीपं ज्योति परं ब्रह्म, दीपं ज्योति सनातनं, दीपं ज्योति हते पापं, दीपनाराय नमस्ते। सुगन्धि पुष्टिवर्धनं वन्दनाथं महादेवं महात्मानं महादेवमहेश्वरं महापापं रकाचनागत्र सुधीर समर्थ। ओम नमः शिवाय रुद्राय सर्वमंगलकामना लगा है। ओम नमः शिवाय रुद्राय नमः पापं पापकर्माहं पापत्मसनल लगा। ओम नमः शिवाय रुद्राय महादेवं महात्मानं महादेवमहेश्वरं महापापं हरं मकराय नमो नमः। ठीक है पाई अनि ल्याएर ढाल्दै परे। ओम नमः शिवाय रुद्राय त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमन्द्रासनं मृत्युमुखमामृतं महादेवं महात्मानं मत्सन्नन्दवारि। ओम नमः शिवाय भित्रे नाही ना पुरुषवळून मुळ्या मारो। ओम नमः शिवाय रुद्राय शिवं शङ्करं रुद्रेशं नीलकण्ठं क्रोधनं भवत्सर्वं भवानी संमूर्तिं जय नमस्ते। ओम नमः शिवाय रुद्राय ते नमः। चन्दन बाबू लगे शिवं शङ्करं रुद्रेशं नीलकण्ठं क्रोधनं भवानी संमूर्तिं जय नमस्ते। ओम नमः शिवाय रुद्राय ते नमः। पाणी ଅଛି ଗୋରୁ ଅଛି ବାହାରେ ଅଛି ଯେଉଁ ମଶା ପଡ଼ିଯିବ ବାହାରେ ଧୋଇଦିଅ। ओम नमः शिवाय रुद्राय सर्वमंगल कामनार्थं परिपूर्णमस्तु। सर्वे नवग्रह वरदा भवन्तु। बाबू।